भगवान् भगवान् भगः भगवान् भगः नन्दी भगवान् भगः नन्दी वनमाली वनमाली हलायुधः हलायुधः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो आदित्यो ज्योतिरादित्यस् आदित्यो ज्योतिरादित्यस् सहिष्णुर् सहिष्णुर् गतिसत्तमः सहिष्णुर्गतिसत्तमः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यस् सहिष्णुर्गतिसत्तमः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा सुधन्वा कंठ परशुर सुधन्वा कंठ परशुर दारुणो दारुणो द्रविणप्रदः दारुणो द्रविणप्रदः द दारुणो is da द्रविण is the dra दारुणो द्रविणप्रदः सुधन्वा कंठ परशुर दारुणो द्रविणप्रदः दिवस्पृक् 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 सर्वदृग्व्यासो सर्वदृग्व्यासो दिवस्पृक् सर्वदृग्व्यासो वाचस्पति वाचस्पति रयो निजः वाचस्पति रयो निजः दिवस्पृक् सर्वदृग्व्यासो वाचस्पति रयो निजः सुधन्वा कंठपरशुर्धारुणो द्रविणप्रदः दिवस्पृक् सर्वदृग्व्यासो वाचस्पति रयो निजः नव श्लोक सुधन्वा कंठपरशुर्धारुणो द्रविणप्रदः दिवस्पृक् सर्वदृग्व्यासो वाचस्पति रयो निजः त्रिसामा सामगस् त्रिसामा सामगस् साम त्रिसामा सामगस् साम निर्वाणं निर्वाणं भेषजं बिषक् भेषजं बिषक् त्रिसामा सामगस् साम निर्वाणं भेषजं बिषक् संन्यासकृच् संन्यासकृच् शमस् संन्यासकृत् शमश् शांतो चमः शांतो संन्यासकृत् चमः शांतो निष्ठा निष्ठा शांतिः परायणम् निष्ठा शांतिः परायणम् संन्यासकृत् चमः शांतो निष्ठा शांतिः परायणम् नव श्लोक त्रिसामा सामगः साम निर्वाणं भेषजं बिषक् संन्यासकृत् चमः शांतो निष्ठा शांतिः परायणम्